इस पाठ के प्रयोगों के बारे में अगली बार जिक्र करेंगे कि कैसे इसका अनुसंधान किया जाए। हालांकि अभी हमारे जो दर्शक हैं वो काफ़ी बड़ी मात्रा में इसकी डिमांड कर रहे थे कि शुद्ध उच्चारण नहीं मिल पा रहा है, पाठ कैसे करना है, यहाँ पर क्या बोलना है, आदि आदि। तो रिकॉर्डिंग के लिए जो इंस्ट्रूमेंट्स की आवश्यकता होती है वो पूरी तरह से हमारे पास उपलब्ध नहीं था, जिस कारण अभी इतनी देर लग रही थी। तो फिर ये मन में विचार हुआ कि रिकॉर्डिंग के लिए इतनी व्यवस्था करना, ये इसकी क्या आवश्यकता है, जो इंस्ट्रूमेंट उपलब्ध है उसी का आधार भी किए दे रहे हैं। तो हो सकता है कि ऑडियो रिकॉर्ड करने के समय कुछ आवाज़ में उतार चढ़ाव हुआ हो, कुछ आगे पीछे बैकग्राउंड में आवाज़ें भी मिलेंगी आपको, उन्हें आप एडजस्ट कर लीजिएगा। पाठ के में अशुद्धि ना हो इसका विशेष ध्यान रखा गया है। फिर भी यदि कुछ उतार चढ़ाव मिलता है तो उसके लिए हम क्षमा प्रार्थी हैं, ध्यान रखें। राम राम। लाभ लीजिए पाठ का। ओम श्री परमात्मने नमः। श्री महाभारत अंतर्गत अथ श्री विष्णु सहस्रनाम स्तोत्रमा यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्ते भूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण कामनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभिभाषत। युधिष्ठिरुवाच किमेकं दैविदं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्जन्तः प्राप्नुर्यो मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनिमुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्मवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः शततोत्थितः। तमेव चार्च नित्यं भक्त्या पुरुषमव्ययं ध्यायन्स्तुवन्नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेर्चिर्नरः तदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवितं देवतानां च भूतानां यो वः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शरणु पापभयापहम्। ज्ञानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वकटकारो भूतभव्य भवत्प्रभुः भूतकृत भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽचरेव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्मनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ठा स्थविरो ध्रुवः। अग्रहायः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतिस्त्रिकुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्ममानो। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरव्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिर्मे आत्मा सर्वयोगविनिःसृतः वसुरसुम्नाः सत्यः समात्मा संहिता समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः
रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्मरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादृतिः निर्देश्य बभुः श्रीमान् मे आत्मा महात्रिधृक् महिषवासो महीभर्ता श्रीनिवासा सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दम्नो हंसः सुपूर्णो भुजगोत्तमः हिरण्यनाभासुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषासृग्वी वाचस्पतिरुदारधीः अग्रणीर्ब्राह्मणैः श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको बन्धुर्निलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृता साधुर्जन्धुर्नारायणो नरः असंख्यो वप्रमेयात्मा विशिष्टः शिष्टकृक्षुचिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदा सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिद्धिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रचन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवोद्भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूति भव्य भवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तिरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानो मप्रमत्तः प्रतिष्ठतः स्कंदः स्कंदधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद् भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्युर्जनेश्वरः अनुकूलः शताव्रतः पद्मी पद्मनिभेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः षडीरभृत् महारिद्धिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः शर्वो भीमः सम्यज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् स्मृतिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मिताशनः उद्भवः क्षोभो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहाः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररधि परमस्पष्ट स्तुष्टा पुष्टा शुभेक्षणः रामो विरामो विर्जो मार्गो नयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोषजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्डः स्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रिणीर्नक्षत्री क्षमः क्षमा समीहनः यज्ञो महजश क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतो मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वाप्नः शुभवशो व्यापी नैकात्मा नैकिकरं कृतो वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकुद्धर्मी सदशक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्तः ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रभूरिदक्षिणः सोमपमृतपा सोमः पुरुजितपुरुषोत्तमः विनयो जयः सत्यसन्धौ दाशारः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दमितविक्रमः अम्भो निधिरनन्दात्मा महोदधिशयोन्दकः
अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मः त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदिस्त्रीदशाध्यक्षो महाशृङ्गाकृतानुकृतो महावराहो गोविन्दः सुषीणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रशगदाधरः वेदाः स्वाङ्गुजितः कृष्णो दृढः शङ्कर्षणो मच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधर्माखण्डपरशूरदारूढो द्रवणप्रदः दिवः स्पृग सर्वदृग्व्यासो वाचस्पतिर्योनिजः त्रिसामा सामघो साम निर्वाणं भेषजं भिषको संन्यासे कृक्ष्मः शान्तो निष्ठा शान्तिपरायणम् शुभांगः शान्तिदः सृष्टः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संक्षेप्ता क्षेमिकृक्षिवः श्रीवत्सवक्षाः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकराश्रयः श्रीमालुकत्र्याश्रयः स्वच्छः श्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्च निसंशयः उदीर्णः सर्वतः शाश्वतस्थिरः भूष्यो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् दर्शिता कुम्भो विशोद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नमितविक्रमः कालनेमिनिः वीरः शौरिः शूरर्जुनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्ये वपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः स्तवः प्रियस्तोत्रं स्तुतिः स्तोतर्णप्रियः पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुम्ना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो द्रप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दित्तिर्मूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नहि का सवा कह किं यतत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तिवत्सलः सुवर्णमर्णो हेमाङ्गो वाराङ्गश्चन्दनाङ्गदी वीरः विस्मः शून्यो घृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृगो सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो विग्रहो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपातो समावर्तो निवृतात्मा दुर्जयो दुर्दिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकशारंगः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरोच्छोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताश्वमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः जग्रोधो दुम्रो श्वतशाणुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तधाः सप्तवाहनः अमूर्तिरङ्घोचिन्त्यो भयकृतभयनाशनः अणुर्बृहत्कृशः स्थूलो गुडभृण्युर्गुडो महान् अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारभृतगतितो योगी योगिशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयतादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होरः प्रियकर्तृदिवर्धनः विहाय शक्तिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्डः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्यः स्वस्थितः स्वस्तिकृस्वस्ति स्वस्तिभुक् स्वस्तिदक्षिणः अरौद्रः कुण्डली चक्री विक्रमयूर्जितशासनः शब्दातिकः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः शमिडाम्बरः
विद्वतमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्त श्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्कः सः प्रजाकरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रापितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तिकृद्यज्ञगुह्यो मन्नमन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देविकी नन्दनः सृष्टा क्षितीशः पापनाशनः शङ्ख भृनन्दिकी चक्री शारङ्गधनवा गदाधरः स्थाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां शेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् स्वमुत्रैः च मानवः वेदान्तको ब्राह्मणः स क्षत्रियो विजयी भवेत् वैश्यो समृद्धः साक्षुद्रसुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्म अर्थार्थे चार्थमाप्नुयात् कामनावाप्नुयात् कामी प्रजार्थे प्राप्नुयात् प्रजां भक्तिमान्यः सदोत्थाय शुचिशतगतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्रधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति अनुत्तमं न भयं क्वचित् आप्नोति वीर्यं तेजस्य विन्दते भवत्यरोगो द्युतिमानबलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापनयापदः दुर्गाण्यतिरित्याशु पुरुषः पुरुषोत्तमं स्तुमन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिः भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धाभक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः सचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीरेण विद्रतानि महात्मनः ससुरासुरगन्धर्वं सयचोरगराक्षसं जगद्विषये वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं चित्रगेव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारो प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग् भूतानि नेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्गते विश्वभुग्व्यः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्दीक्षते पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्यं भजन्ति ये पुष्कराक्षं न यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसहस्रायां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्म युधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् अथ ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय क्षमा प्रार्थना आवाहनं न जानामि तवार्चनं पूजां चैव न जानामि क्षम्यतां परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देवं परिपूर्णं ततस्तु मे त्राहि मां शरणागतं त्राहि मां शरणागतं रक्ष रक्ष परमेश्वर
कृपा परमेश्वर, क्षमा परमेश्वर, शंभो।